श्रीगरुडाष्टोत्तरशतनामस्तोत्रम्। श्रीदेव्युवाच देवदेव महादेव सर्वज्ञकरुणानिधे स्तोतुमिच्छामि दाक्ष्यस्य नाम्नामष्टोत्तरं शतम्। ईश्वर उवाच शृणु देवी प्रवक्ष्यामि गरुडस्य महात्मनः नाम्नामष्टोत्तरशतं पवित्रं पापनाशनम्। अस्य श्रीगरुडनामष्टोत्तरशतमहामन्त्रस्य ब्रह्मा ऋषिः अनुष्टुप् छन्दः गरुडो देवता प्रणवो बीजं विद्याशक्तिः वेदादिकीलकं पक्षिराजप्रीत्यर्थे जपे विनियोगः। ध्यानम् अमृतकलशहस्तं कान्तिसम्पूर्णदेहं सकलविबुधवन्द्यं वेदशास्त्रैरचिन्त्यं कनकरचिरपक्षोद्धूयम् आनाण्डकोलं सकलविषविनाशं चिन्तयेत् पक्षिराजम्। स्तोत्रम् वैनतेयः खगपतिः काश्यपेयो महाबलः तप्तकाञ्चनवर्णाभः सुपर्णो हरिवाहनः छन्दोमयो महातेजाः महोत्साहो महाबलः ब्रह्मण्यो विष्णुभक्तश्च कुन्देन्दुधवालाननः चक्रपाणिधर श्रीमान् नागारिर्नागभूषणः विद्वन्मयो विशेषज्ञः विद्यानिधिरनामयः भूतितो भुवनत्राता भयः भक्तवत्सलः सप्तसन्तो मयो पक्षिः सुरासुरसुपूजितः भुजङ्गभुक्कच्चपाशी दैत्यगन्धारुणानुजः निगमात्मा निराधारो निस्त्रैकुण्यो निरञ्जनः निर्विकल्पः परञ्ज्योतिः परात् परतरः परः शुभाङ्गः शुभदः शूरः सूक्ष्मरूपी बृहत्तनुः विशासी विजितात्मा च विजयो जयवर्धनः अजास्यो जगदीशश्च जनार्दनमहाध्वजः घनः सन्तापविच्छेता जरामरणवर्जितः कल्याणदः कलातीतः कलाधरसम्प्रभः सोमभः सुरसङ्गेशः यज्ञाङ्गो यज्ञभूषणः वज्राङ्गो वरदो वन्द्यो वायुवेगो वरप्रदः महाजवो विदारी च मन्मथप्रियबान्धवः यशोर्नामानुष्टभजः मारकोऽसुरभञ्जनः कालज्ञः कमलेशश्च कलिदोषनिवारणः स्तोमात्मा च त्रिवृन्मूर्धा भूमकायत्रिलोचनः सामगानरतस्रग्वी स्वच्छन्दगद्रक्रणीः विनदानन्दन श्रीमान् विजितारादिसङ्कुलः पदद्वरिष्ठः सर्वेशः पापः पापमोचकः अमृतांसोऽमृतवपुः आनन्दगतिरक्रणीः सुधाकुम्भधरः गरुडो भगवान् स्तोत्रः स्तोपस्वर्णवपुस्वराट् विद्युन्निभो विशालाङ्गो विनतादास्यमोचकः इतीदं परमं गुह्यं गरुडस्य महात्मनः
नाम्नामष्टोत्तरं पुण्यं पवित्रं पापनाशनं गीयमानं मया गीतं विष्णुना समुदीरितं सर्वज्ञत्वं मनोज्ञत्वं कामरूपत्वमेव वा अमरत्वं ऋषित्वं वा गन्धर्वत्वमथापि वा अनिमादिगुणं चैव अष्टभोगं तथा भवेत् इदं तु दिव्यं परमं रहस्यं सदा सुजप्यं परमात्मयोगिभिः मनोहरं हर्षकरं सुखप्रदं फलप्रदं मोक्षफलप्रदं च इति ब्रह्माण्डपुराणान्तर्गतं गरुडाष्टोत्तरशतनामस्तोत्रं सम्पूर्णम्।